జన్మాద్యస్య యతోన్వయాత్ ఇతరతశ్చ అర్థేషు అభిజ్ఞస్వరాట్ తేనే బ్రహ్మ హృదయ ఆదికవయే ముహ్యంతియం సూరయః తేజోవారి మృదాం యథా వినిమయో యత్ర త్రిసర్గో మృష ధామన స్వేన సదా నిరస్తకుహకం సత్యం పరం ధీమహి ధర్మ ప్రోజ్జితకైతవోత్ర పరమో నిర్మత్సరాణాం సతాం వేద్యం వాస్తవమత్ర వస్తు శివదం తాపత్రయోన్మూలనం శ్రీమద్భాగవతే మహామునికృతే కిం వా పరైరీశ్వరః సద్యో హృద్యవరుధ్యతే త్రికృతిభిః శుశ్రూషుభిస్తక్షణాత్ నిగమకల్పతరోర్గలితం ఫలం శుకుముఖాదమృతద్రవసంయుతం పిబత భాగవతం రసమాలయం ముహురహో రసికాః ఉవిభావుకాః హరయే నమః. శ్రీమద్భాగవత పురాణం ఆరంభణీయం వా అనారంభణీయం వా ఇది ప్రశ్నః సముదితః. అర్థాత్ సర్వేషాం గ్రంథానాం అధ్యయనకాలే అస్మాభిః ఇదం ఆలోచనీయం భవతి. కిమయం గ్రంథః అస్మాభిః పఠితుం ఆరంభణీయః ఉత అనారంభణీయః ఇతి. కుతః ఇతి చేత్ క్వచిత్ గ్రంథే కిం భవతి తత్ర భగవద్విచారః అయం గ్రంథః ఇతి ఉపరి తత్ర లిఖ్యతే. అనంతరం గ్రంథస్య అంతః కిం వర్తతే ఇతి యది వయం పశ్యామః తర్హి తత్ర పాక విషయే కశ్చన విషయః నిరూపితో భవతి. తర్హి కిం భవతి గ్రంథస్య నామధేయం కిం? బ్రహ్మజిజ్ఞాసా ఇది వర్తతే గ్రంథస్య నామధేయం. అంతే గ్రంథస్య ప్రతిపాదనీయ విషయ కహ భవతి? పాక విషయ. ఏవంచేత్ అధికారీ అత్ర కహ భవతి? ఇదానీం పాకం కథం కరణీయం ఇది జ్ఞాతుం యోయం ఇచ్చతి సహ కిం అధికారీ మాత్ర అథవా బ్రహ్మజ్ఞానం ఏన ఇష్టం అస్తి సహ అధికారీ వా కిమపి న జ్ఞాయతే తత్ర అతః అధికారీ విషయః ప్రయోజనం సంబంధః ఇతి చత్వారి కారణాని భవంతి గ్రంథస్య ఆరంభణీయత్వే. అతః ఏతత్ చత్వారి వర్తతే వా న వా ఇతి అస్మాభిః పరిశీలనం కరణీయం. అత్రాపి అయమేవ విచారః కిం భాగవత గ్రంథః అస్మాభిః అధ్యేతుం యోగ్యః ఉత న? ఇది యోగ్యః భవతి తర్హి కః అధికారి వదతు. కః అధికారి ఇత్యస్య అర్థః కః? కః కేన వా అయం గ్రంథః పఠనీయః ఇతి. అతః ఇదానీం అధికారీ కః? కః విషయః భాగవతే నిరూప్యతే ఇతి ద్వితీయః. అనంతరం కిం ప్రయోజనం అస్య గ్రంథస్య అధ్యయనేన కిం ప్రయోజనం? ఏతత్ సర్వం అస్మాభిః వక్తవ్యం భవతి. అనంతరం గ్రంథే యోయం విషయః ప్రతిపాదితో వర్తతే తస్య విషయస్య గ్రంథస్య చ కః సంబంధః ఇతి వక్తవ్యం. కుతః మయా ఉక్తం కిల గ్రంథస్య నామధేయం కిం? బ్రహ్మజిజ్ఞాసా ఇతి. గ్రంథస్య అంతః కిం లిఖ్యతే? పాక విషయః లిఖ్యతే. తత్ర గ్రంథస్య తద్గత విషయస్య చ సంబంధో నాస్తి. ప్రతిపాద్య ప్రతిపాదక భావ సంబంధః భవేత్. ప్రతిపాద్యః కః? విషయః. కః విషయః? పాక విషయః వర్తతే. ప్రతిపాదకం కిం? ప్రతిపాదకః కః? గ్రంథః. గ్రంథః తస్య నామధేయం కిం? బ్రహ్మజిజ్ఞాసా ఇది వర్తతే.
किं ब्रह्मजिज्ञासा तत्र निरूपितो वा नैव निरूपितः एवञ्च ग्रन्थस्य तद्गत विषयस्य च प्रतिपाद्य प्रतिपादकभाव सम्बन्धः नास्ति ग्रन्थः प्रतिपादको भवति तद्गतः विषयः प्रतिपाद्यः भवति अतः सर्वत्रापि आरम्भकाले एतद् अस्माभिः अवश्यम् आलोचनीयम् इति उच्यते अतः अत्र कः इदानीम् इति अतः अत्र उच्यते विषयः कः अत्र अत्र विषयः कः अस्माकं विषयः धर्मः भागवतग्रन्थे कः प्रतिपाद्यते विषयः कः धर्मः अनन्तरं साक्षात् भगवान् श्रीकृष्णः अत्र प्रतिपादितो वर्तते एवञ्च विषयः कः धर्मः अनन्तरं साक्षात् भगवान् श्रीकृष्णः अयमेव विषयः अनन्तरम् अधिकारी कः भवति इदानीं यस्य फलं किं फलं किं प्रयोजनं किं मोक्षः एव प्रयोजनं भागवत अध्ययनस्य फलं किं साक्षात् मोक्षः एवञ्च अधिकारी कः भवति यस्य मोक्षेच्छा वर्तते मोक्षविषयक इच्छा यस्य मनसि वर्तते सः एव अधिकारी भवति ज्ञातं वा इदानीं भागवते किमुच्यते मोक्षः कथम् उपलभ्यते इति उच्यते त्रिविक्रमः किम् इच्छते अतीव धनं सम्पादनीयम् इति तस्य इच्छा वर्तते यदि एवम् इच्छा भवति तर्हि मोक्षः तत्र प्रतिपाद्यते अस्य इच्छा पुनः अन्या वर्तते तर्हि अयं जनः अस्य ग्रन्थस्य कथम् अधिकारी भवति न भवति अतः प्रयोजनं मोक्षः विषयः धर्मः तथा श्रीकृष्णः प्रयोजनं मोक्षः अधिकारी कः भवति यस्य मोक्षविषयकविच्छा वर्तते स एव अधिकारी भवति सम्बन्धः कः ग्रन्थस्य नामधेयं किं श्रीमद्भागवतम् भागवतम् इत्यस्य अर्थः कः भगवत्सम्बद्धः विषयः धर्मः अथवा भागवतं नाम साक्षात् भागवतोत्तमः भागवतं श्रीकृष्णः एव अतः कृष्णः अत्र विषयः धर्मः अत्र विषयः प्रयोजनं मोक्षः प्रयोजनस्य इच्छा यस्य वर्तते सः अधिकारी भवति एवञ्च ग्रन्थस्य तथा तद्गतविषयस्य च प्रतिपाद्यप्रतिपादकभावसम्बन्धः वर्तते अतः अयं ग्रन्थः अस्माभिः पठितुम् आरम्भणीयः आरम्भणयोग्यः वर्तते इति निश्चयेन तत्र प्रवृत्तिं कुर्मः इति उच्यते अत्र तदेव अतः आरम्भे किमुक्तं धर्मप्रोज्जितकैतवोत्तरपरमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तुशिवदं तापत्रयोन्मूलनं तदेव अत्र लिखितं वर्तते धर्मः कीदृशः धर्मः निष्कामधर्मः अत्र विषयः प्रोज्जितकैतवः अत्र धर्मः विषयः प्रोज्जितकैतवः इत्यस्य अर्थः कः प्रोज्जितकैतवो नाम फल अनपेक्षया ईश्वरार्पणेन परमः यः धर्मः वर्तते स तु धर्मः एव अत्र विषयो भवति इति अत्र लिखितमस्ति अतः धर्मप्रोज्जितकैतवः इत्यस्य अर्थः कः प्रोज्जितकैतवः नाम फलरहितः अथवा फलकामनारहितः परमः इत्यस्य अर्थः कः नाहङ्कर्ता हरिकर्ता तत्पूजा कर्म चाखिलम् इति भगवति कर्तृत्वसमर्पणं करणीयम्
అనంతరం భగవతి కర్తృత్వం ముఖ్య కర్తృత్వం స్వతంత్ర కర్తృత్వం భగవతి వర్తతే అస్మాసు భగవదధీన కర్తృత్వం వర్తతే ఇది అస్మాభి జ్ఞాతవ్యం. తాదృశ పురుష అత్ర అధికారీ భవతి. పునః కీదృశాః అత్ర అధికారిణః భాగవత గ్రంథస్య అధ్యయనార్థం అధికారిణః కే తితిక్షవః కారుణికాః సుహృదః సర్వదేహినాం అజాత శత్రవః శాంతాః సాధవః సాధుభూషణాః. అర్థాత్ ఏషాం తితిక్షా వర్తతే సర్వం ఏ సహంతే తే తితీక్షాశాలినః తితీక్షవః ఇతి వర ఉచ్యతే. అనంతరం గృణాలవః కృపాలవః ఏ వర్తంతే సర్వేషు ప్రాణీషు అస్మాకం దయా భవేత్. యస్మిన్ మనసి సర్వేషు ప్రాణీషు దయా సముత్పన్నా భవతి సహ కృపాలుః భవతి దయాలుః భవతి. ఏతే దయాలవః ఏవ అత్ర అధికారిణః. తదే ఉక్తం కారుణికాః ఇతి ఉచ్యతే. అనంతరం సుహృదః. సుహృదః నామ సర్వేషు పురుషేషు అస్మాకం స్నేహః భవేత్. కుత్రాపి ద్వేషః నైవ కరణీయః సః సుహృద్ భవతి. అనంతరం సర్వదేహినాం సుహృదః సర్వేషు పురుషేషు అస్మాకం స్నేహః భవేత్. తదానీం సుహృత్వం సిద్ధ్యతి. ఏవంచ సుహృదః అజాత శత్రవః ఇది వర్తతే. అజాత శత్రవః ఇత్యస్య అర్థకః కస్మిన్నపి పురుషే అయం మమ శత్రుః ఇతి దృష్టిః న భవేత్. అజాత శత్రుః నామ అస్మాకం భావన తదా భవేత్ ఇతి అర్థః. అస్మాకం భావన అన్యః కోపి పురుషః వర్తతే. మాం దృష్ట్వా మాం శత్రుభావనయ సహ విచారం కరోతి మయా కిం కరణీయం భోః తత్ర కిమపి కర్తుం న శక్యతే. పరంతు అస్మాకం మనసి అయం మమ శత్రుః ఇతి భావన న భవేత్ సహ అజాత శత్రుః భవతి ఇత్యర్థః. తావదేవ అస్మాన్ దృష్ట్వా ఇది అన్యేషాం మనసి శత్రుభావన భవతి చేత్ అస్మాభిః కిమపి కర్తుం న శక్యతే. అతః అస్మాకం మనసి అన్యేషు విషయేషు అన్యేషు శత్రుభావన న భవేత్. అనంతరం శాంతాః ఇతి వర్తతే. శాంతాః నామ కిం? శాంతాః నామ శమో మన్నిష్ఠతా బుద్ధేః ఇతి వర్తతే. దమః శమః ఇతి ఉచ్యతే. దమః నామ ఇంద్రియ నిగ్రహః. శమః నామ భగవన్నిష్టా బుద్ధిః శమః ఇతి ఉచ్యతే. అస్మాకం మనః భగవతి భవేత్. తర్హి అయం శాంతః ఇతి ఉచ్యతే. జ్ఞాతం వా? కః శాంతః భవతి? యస్య మనః భగవతి భవతి భగవంతం ఇచ్చతి సః పురుషః శాంతః భవతి. భారతదేశే కిం క్రియతే? భారతదేశే సర్వత్రాపి షష్టి వర్షానంతరం షష్టి పూర్తి శాంతిః ఇతి శాంతి ప్రక్రియ అత్ర ఆచర్యతే అస్మాభిః. సప్తతి వర్షానంతరం ఉగ్రరథ శాంతిః భీమరథ శాంతిః ఇత్యాది రూపేణ షష్టి వర్షానంతరం శాంతిః భవతి. సప్తతి వర్షానంతరం పునః శాంతి క్రియతే. అశీతి వర్షానంతరం పునః శాంతిః క్రియతే. తత్ర కిం క్రియ కిం ఉచ్యతే? షష్టి శాంతిః ఇత్యేవ తస్య నామధేయం వర్తతే. షష్టి పూర్తి శాంతిః. యదా షష్టి వర్షాణి సంపన్నాని భవంతి తదనంతరం తస్మిన్ కాలే ఏవ శాంతిః క్రియతే. శాంతిః నామ కిం? శాస్త్రే ఉచ్యతే
तव इदानीं षष्टिवर्षाणि समुत्पन्नानि पूरितानि अतः इतः परं त्वया जगद्विषये अतीवचिन्ता न करोतु भगवद्विषये तव मनः प्रवृत्तिं करोतु इति सूचनार्थं शान्तिः इति क्रियते अतः अत्र शान्ताः ये वर्तन्ते शान्ताः नाम किं भगवन्निष्ठबुद्धयः ते अधिकारिणः अनन्तरं साधवः इति वर्तते साधवः इत्यस्य अर्थः कः साधवः नाम समीचीनस्वभावशीलाः उत्तमस्वभाववन्तः स्वभावः तेषाम् उत्तमः भवेत् ते साधवः इति उच्यन्ते अनन्तरं साधुभूषणाः साधुभूषणाः इत्यस्य अर्थः कः सत्कर्म यद्वर्तते सत्कर्म आचरणमेव मम भूषणम् इति येषां मनसि वर्तते ते साधुभूषणाः साधु नाम सत्कर्म सत्कर्म आचरणमेव मम भूषणं भवति दुष्कर्म कदापि मया नैव अनुष्ठेयम् इति यस्मिन् मनसि वर्तते सः साधुभूषणः भवति एवञ्च अत्र अधिकारिणः के तितिक्षवः कारुणिकाः सुहृदः सर्वदेहिनाम् अजातशत्रवः शान्ताः साधवः साधुभूषणाः मय्यनन्येन भावेन भक्तिं कुर्वन्ति ये दृढाम् इत्यादि सतां लक्षणं सज्जनाः इत्यस्य सज्जनानां लक्षणं किम् इति चेत् मय्यनन्यभावेन ये दृढां भक्तिं कुर्वन्ति ते सज्जनाः के सज्जनाः भवन्ति भगवती येषां दृढा भक्तिर्वर्तते ते सज्जनाः इति विचारः अनन्तरं सतां मात्सर्यम् अर्जुनस्य एकलव्यैव कुत्रचित् दृश्यते सज्जनेषु मात्सर्यं वर्तते वा न वा अर्जुनः इदानीं सज्जनो वा असज्जनो वा अर्जुनः सज्जनः सज्जनः न इत्यस्य अर्थः कः मात्सर्यरहिताः इति वर्तते कदाचित् सज्जनेष्वपि किञ्चित् मात्सर्यं भवति तत् सह्यम् अर्जुनः आसीत् एकलव्यं स्वीकृत्य अर्जुनमनसि किञ्चित् मात्सर्यम् आसीत् अथापि अर्जुनः सज्जनः एव भवति इति उच्यते कदाचित् कुत्रचित् दृश्यते सर्वेषु सज्जनेषु मात्सर्यम् आवश्यकम् इति नोच्यते कदाचित् केषुचित् पुरुषेषु किञ्चिदिव कदाचित् एकवारं वा द्विवारं वा किञ्चित् मात्सर्यं भवति तद् अपरिहार्यम् इति दृष्ट्वा तज्जनत्वम् एवं तद् वर्जनीयम् उत्तमेषु ज्ञानार्थिनः परन्तु यन्मात्सर्यं वर्तते तत् मात्सर्यम् अस्माभिः वर्जनीयम् सर्वदा उपेक्षणीयम् हातव्यम् कुतः अस्माभिः ज्ञानं प्रार्थ्यते किल अतः उत्तमेषु विषये अस्माकं मात्सर्यं कदापि न भवेत् मात्सर्यम् इत्यस्य अर्थः कः परोत्कर्ष असहिष्णुत्वं मात्सर्यम् अथवा पद्मावती परोत्कर्ष असहिष्णुत्वं तत्र इदानीम् अर्जुनस्य मनसि एवम् आसीत् इति किम् आसीत् एकलव्यः मत्तोपि धनुर्वेदविषये किञ्चिदधिकं ज्ञातवान् इति तस्य यः उत्कर्षः आसीत् तादृश उत्कर्षं न सहते यदि तर्हि मात्सर्यं भवति मात्सर्यं न करणीयम् यतः असूया मात्सर्यं तत् एकमेव भवति
अतः कृष्णः वारं वारं वदति किं वदति ज्ञानं विज्ञानसहितं इदं वक्ष्याम्यनसूयवे अनसूये अनसूयवे अहं वक्ष्यामि नवम अध्याये प्रारम्भश्लोके भगवद्गीतायां श्रीकृष्णः वदति ज्ञानं विज्ञानसहितं यद् ज्ञात्वा मोक्षसे शुभात् तत्र किं वदति राजविद्या राजगुह्यं प्रवक्ष्याम् अनसूयवे अनसूयवे अहं प्रवक्ष्यामि यस्मिन् मनसि असूया भवति अर्थात् मात्सर्यं भवति तं प्रति ज्ञानोपदेशः नैव करणीयः अतः ज्ञानार्थिना मात्सर्यं त्याज्यम् इति उच्यते उत्तमेष्वात्मनो नित्यं मात्सर्यं परिवर्जयेत् कुरुते यत्र मात्सर्यं तत्तस्यैव विहीयते इति उच्यते उत्तमं पुरुषं दृष्ट्वा यदि मात्सर्यम् आचर्यते तर्हि अस्माकं न्यूनता भवति अतः तन्मात्सर्यं त्याज्यम् इति उच्यते अनन्तरम् अत्र वेद्यं वास्तव अत्र अयमर्थः समुत्पन्नः इदानीं धर्मप्रोज्झितकैतवोत्र परमः निर्मत्सराणां सताम् अत्र उक्तं निर्मत्सराणां सतां परमः ईश्वरार्पणेन प्रोज्झितकैतवः प्रोज्झितकैतवः नाम फल अनपेक्षया कृतः धर्मः अस्मिन् भागवते विषयः भवितुम् अर्हति अत्र कः विषयः धर्मः विषयः भागवते कीदृशः सः धर्मः निर्मत्सराणां सतां परमः प्रोज्झितकैतवः धर्मः अत्र विषयः इति अत्र उच्यते प्रोज्झितकैतवो नाम फल अनपेक्षया परमः इत्यस्य ईश्वरार्पणेन ईश्वरार्पणबुद्ध्या यत् आचर्यते सः धर्मः अत्र विषयः भवति अनन्तरं वेद्यं वास्तवमत्र वस्तु शिवदम् इति वर्तते अन्यदेव अत्र अर्थः उच्यते वास्तवं नाम किं वास्तवं नाम नित्यनिरस्तदोषपूर्णगुणं वास्तवं निरस्तदोषपूर्णगुणं वास्तवं निरस्ताखिल दोषं यत् आनन्दादिमहागुणं सर्वदा परमं ब्रह्म तस्माद् वास्तवमीर्यते अतः अत्र वास्तवम् इत्यस्य अर्थः कः वास्तवं नाम साक्षात् श्रीकृष्णः ब्रह्म श्रीकृष्णः वास्तवं वेद्यं किं वास्तवं वास्तवं नाम किं ब्रह्म वास्तवम् इति कुतः उच्यते इति चेत् वास्तवं नाम नित्यनिरस्तदोषपूर्णगुणं नित्यनिरस्तदोषपूर्णगुणः कः श्रीकृष्णः एव अतः अत्र विषयौ द्वौ वर्तेते एकः कः विषयः भागवतग्रन्थस्य धर्मः कीदृशः धर्मः प्रोज्झितकैतवः धर्मः अनन्तरं सतां निर्मत्सराणां सतां परमः प्रोज्झितकैतवः धर्मः अत्र विषयः इति एकः विषयः अपरः विषयः कः वास्तवं वेद्यम् इति उक्तं वेदनीयं किम् अत्र ज्ञेयं किम् अत्र वास्तवं वास्तवं नाम किं श्रीकृष्णः वास्तवं ब्रह्म वास्तवम् इति उच्यते ब्रह्म वास्तवम् इति कुतः उच्यते नित्यनिरस्तदोषपूर्णसद्गुणः कः भवति कृष्णः ब्रह्म भवति अतः नित्यनिरस्तदोषपूर्णसद्गुणं ब्रह्म अत्र वास्तवं तदेव वेद्यं वेदयितुं योग्यं वेद्यं ज्ञातुं योग्यं ज्ञेयं प्रमातुं योग्यं प्रमेयं तदेव अत्र विषयः एवञ्च कः विषयः एकः विषयः धर्मः अपरः विषयः पुनः साक्षात् श्रीकृष्णः
वेद्यं वास्तवम् अत्र वस्तु अनन्तरं वास्तवं कीदृशं भवति वस्तु भवति वस्तु इत्यस्य अर्थकः वस्तु इत्यस्य अप्रतिहतं नित्यं यद्वर्तते तत् वस्तु इति शास्त्रे उच्यते कृष्णस्य केनापि प्रतिहतः न भवति कृष्णः अतः अप्रतिहतं ब्रह्म भवति अनन्तरं नित्यं भवति कदापि ब्रह्मणः नाशो नास्ति कृष्णस्य नाशो वर्तते वा नास्ति अतः ब्रह्मात्मकं श्रीकृष्णः ब्रह्मात्मकः श्रीकृष्णः सः नित्यम् अनन्तरं स एव तदेव अप्रतिहतो वर्तते कृष्णः अतः अप्रतिहतं नित्यं यत् ब्रह्म वर्तते तत् अस्मिन् ग्रन्थे वेद्यं भवति एवञ्च वास्तवं नाम ब्रह्म वस्तु नित्यम् अप्रतिहतं तत् किं वेद्यं ज्ञातुं योग्यं वेद्यं भवति वस्तु अनन्त स्कान्दपुराणे तदुक्तं वस्तु इति कुतः उच्यते वसनाद् वासनाद् वस्तु नित्या प्रतिहतं यतः वासेन इदं यतस्तुन्नम् अतस्तद्ब्रह्म शब्यते इति तत्र उक्तमस्ति कुत्र स्कान्दपुराणे वस्तु नाम किम् इति उक्तं वसनात् वासनात् वस्तु भवति वसनात् भवति वास्तवं परब्रह्म नारायणः वर्तते सदा सकलदोषदूरः आनन्दादि महागुणसम्पूर्णः वर्तते अतः सः वास्तवम् इति उच्यते इति नित्यसंहितायाम् उक्तम् एवं वसनात् वासनात् वसनात् सर्वेषु देशेषु भगवान् वर्तते अतः वसनात् वस्तु इति उच्यते अनन्तरं वासनात् अस्मिन् विष्णो सर्वमपि जगत् उदरे वर्तते अतः वसनात् वासनात् वस्तु इति उच्यते श्रीहरिः वस्तु इति उच्यते स्कान्दपुराणे तथैव उक्तं यतः जगति सर्वत्र अयं भगवान् श्रीकृष्णः व्याप्तः एवं सर्वं जगत् तस्य उदरे एव प्रलयकाले वर्तते अतः भगवान् श्रीकृष्णः वस्तु इति उच्यते अनन्तरं वस्तुशब्दस्य अवयवार्थः एवम् अनन्तरं रूढ्यर्थः कः वस्तु इत्यस्य नित्यं सर्वत्र व्याप्तवान् इति रूढ्यर्थः एवञ्च जीवेषु अन्तस्थित्वा भगवान् किं करोति संसारदुःखं स एव तेषां प्रति ददाति अतः वस्तु इति तत्र भगवतः नामधेयं भवति किं वा परैः ईश्वरः सद्यो हृद्यवरुध्यते इति उक्तं किं वा परैः परैः किं परैः इत्यस्य अर्थः कः परैः नाम धर्मः वर्तते अर्थकाममोक्ष इति वर्तते अर्थकामादिकथनैः परैः अर्थकामादिकथनैः किं वा इत्यर्थः अर्थात् अस्य ग्रन्थस्य इदानीं विषयः कः इति अत्र उच्यते धर्मः विषयः इति उक्तम् अर्थः विषयः इति कुतः नोक्तः कामः विषयः इति कुतः नोक्तः इति चेत् परैः किम् इति उच्यते कामः विषयः अर्थः विषयः इति कथनेन किम् अस्माकं मोक्षरूपं फलम् उपलभ्यते वा नैव उपलभ्यते अतः अत्र कः विषयः धर्मः विषयः एवञ्च यदि धर्मः ज्ञातो भवति तर्हि अस्माकं मोक्षरूपं फलम् उपलभ्यते अतः ग्रन्थस्य फलं किं मोक्षः मोक्षरूपं फलं कदा उपलभ्यते धर्मज्ञाने सति अतः अत्र धर्मः विषयः इति उक्तं न पुनः
अर्थः विषयः कामः विषयः इति नैव कथितः तदेव अत्र उच्यते किं वा परैः ईश्वरः सद्यो हृद्यवरुध्यते अत्र कृतिभिः इति तत्सर्वम् उच्यते धर्मार्थकाममोक्षाणाम् एकमेव पदं यतः अवरोधो हृदीशस्य पृथग्वक्षेण तानहम् इति सद्यः शब्दः अपेक्षितः इति तत्क्षणात् इति आपेक्षिकः इति तत्क्षणात् इति उच्यते न च असम्पूर्णाधिकारिणां तत्क्षणात् अवरुध्यत इति सद्यः शब्दः अधिकारीविषयफलानां स्मरणात् किं भवति अस्माकं फलाधिक्यं भवति इति अत्र उच्यते इदानीं किमुक्तं भवति इदानीं धर्मप्रोज्झितकैतवोत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदम् अनन्तरं कीदृशं तत् वास्तवं वेद्यं वास्तवम् इत्युक्तं वास्तवम् इत्यस्य अर्थः कः ब्रह्म इत्यर्थः ब्रह्म कः विष्णुः श्रीकृष्णः एव ब्रह्मपदेन वाच्यः एवञ्च तत् कीदृशं भवति वस्तु भवति अनन्तरं किं शिवदं मङ्गलदं मोक्षरूपफलदं भवति अनन्तरं तापत्रयोन्मूलनम् आदिभौतिक आध्यात्मिक आदिदैविक इति तापत्रयं यद्वर्तते तस्य उन्मूलनं करोति एतद् ब्रह्म अतः तापत्रयोन्मूलनं किं तापत्रयोन्मूलनं वास्तवं वस्तु शिवदं वास्तवम् अत्र वेद्यं वेद्यं नाम वेदितुं योग्यं वेद्यं ज्ञातुं योग्यं ज्ञेयम् इत्यर्थः एवञ्च श्रीमद्भागवते महामुनिकृते इति उक्तं तदर्थज्ञानम् अस्माकं ज्ञातं किं महामुनिकृते महामुनिः कः वेदव्यासः वेदव्यासेन विरचिते श्रीमद्भागवते श्रीमद्भागवते ग्रन्थे विषयः प्रोज्झितकैतवः निर्मत्सराणां सतां परमः धर्मः विषयः इति अन्वयः कुत्र महामुनिकृते श्रीमद्भागवते विषयः अपरः विषयः कः तापत्रयोन्मूलनं शिवदं वस्तु अत्र वा वेद्यं वास्तवम् इति विषयद्वयम् अत्र निरूपितं वर्तते अनन्तरं किं वा परैः ईश्वरः तदेव उच्यते परैः किं वा अर्थः विषयः इति नोच्यते कामः विषयः इति नोच्यते ईश्वरः सद्यः हृदि अवरुध्यते अत्र कृतिभिः शुश्रूषुभिः तक्षण इति उक्तम् इदानीं किम् उच्यते फलं किम् इति प्रश्ने अत्र उच्यते फलं किं नाम साक्षात् ईश्वरस्य अपरोक्षज्ञानं भवति तद् अपरोक्षज्ञानानन्तरमेव अस्माकं मोक्षः उपलभ्यते अतः अपरोक्षज्ञानम् एव अस्माकम् अस्य ग्रन्थस्य अध्ययनस्य फलं भवति इति उच्यते तदेव उच्यते ईश्वरः सद्यः एव हृदि अवरुध्यते अस्य ग्रन्थस्य अध्ययनेन किं भवति सद्यः एव एतत्क्षणमेव इदानीम् एव हृदि ईश्वरः अवरुध्यते ईश्वरः भक्तिपाशबद्धः ईश्वरः अस्माकं हृदये अवरुध्यते आगत्य तिष्ठति अत्रैव साक्षात् भगवद्दर्शनम् अस्माकं सञ्जायते ज्ञातं वा अनन्तरं वर्तते केषां भवति एतत् फलं सर्वेषां नाम शुश्रूषुभिः कृतिभिः शुश्रूषुभिः इत्यस्य अर्थः कः गुरुशुश्रूषा येन विहिता वर्तते गुरोः सेवा येन कृता वर्तते तस्य शिष्यस्य अस्य ग्रन्थस्य अध्ययन अनन्तरं
साक्षात् श्री कृष्णः तस्मिन् हृदि आगच्छति प्रत्यक्षो भवति। गुरूपदेशं विना एतद् ज्ञातुं न शक्यते इति उच्यते। यतः भागवतं वर्तते, भागवतस्य इङ्ग्लिष् मध्ये व्याख्यानं भवति, कन्नड मध्ये भवति, अन्यत्रापि व्याख्यानं भवति, परन्तु अस्य पठनेन पूर्णरूपेण ज्ञानं न भवति। अतः गुरूपदेशपूर्वक अध्ययनेन भागवतस्य समीचीनं ज्ञानं भवति। तादृशज्ञानस्य अनुसन्धानेन किं फलम् उपलभ्यते? अस्माकं साक्षात् श्रीकृष्णः अस्माकं पुरतः आगच्छति, अथवा अस्माकं हृदये ध्यानकाले साक्षात् ईश्वरः श्रीकृष्णः झटिति तत्र आगत्य तिष्ठति। अत्र शब्दद्वयं वर्तते। किं वर्तते शब्दद्वयम्? एकः शब्दः वर्तते सद्यः। सद्यः मीन्स् किम्? सद्यः मीन्स् नौ, नौ ओन्लि, सद्यः इदानीम् इत्यर्थः। अनन्तरम् उच्यते तत्क्षणात् इति वर्तते, पुनः एतत्क्षणे एव आगच्छति। सद्यः नाम इदानीम्, इदानीम् इति कथनादपि एतत्क्षणमेव इति कथनम् अधिकतरं भवति, ज्ञातं वा? इदानीम् आगच्छति, मया इदानीं पद्मावती पृच्छति, पद्मावतीं भवन्तः पृच्छन्ति, ए सुरेशाचार्यः कदा आगच्छति पाठार्थम्? ए इदानीम् आगच्छति, इदानीम् आगच्छति, इदानीम् आगच्छति, इदानीम् इदानीं नाम पञ्चनिमेषाः भविष्यन्ति, एवं किल? तत् सद्यः भवति। एतत् क्षणं तस्य किञ्चित् आधिक्यं वर्तते, ज्ञातं वा? तद्वदेव केषाञ्चित् पुरुषाणां भागवतस्य अध्ययनानन्तरं सद्यः इदानीं भगवतः साक्षात्कारः भवति। पुनः अन्येषां केषाञ्चित् विशेषज्ञानिनां पुनः भागवत अध्ययनानन्तरं श्रवणानन्तरं तत् क्षणमेव भगवान् भगवतः साक्षात्कारो भवति। तद्वदेव परीक्षित् राजा वर्तते। परीक्षित् राज्ञः किम् अभूत्? परीक्षित् राजा आसीत् किल, तस्य पुनः भागवतश्रवणानन्तरं मरणं सञ्जातम्, अनुक्षणमेव तस्य मोक्षः उपलब्धः। कालव्यत्ययः नासीत्, कालव्यत्यासोपि नासीत्। अतः अत्र पदद्वयं तत्र निक्षिप्तम् इति उच्यते। सद्यः शब्दः आपेक्षिकः, इदानीम्, इदानीं नाम आपेक्षिकः वर्तते। इदानीम् इत्यस्य एतस्मिन् दिने इत्यपि भवति, एतस्मिन् एतस्यां घण्टायाम् इति भवति। अतः किम् उच्यते? केषाञ्चित् पुरुषाणाम् असम्पूर्ण अधिकारिणां तत्र तत्क्षणात् अवरुध्यते इति सद्यशब्दः। अतः असम्पूर्णाधिकारिणां तत्क्षणात् अवरुध्यत इति सद्यशब्दः, अत्र न सद्यशब्दः। सम्पूर्ण अधिकारिणः ये वर्तन्ते तेषां पुनः तत्क्षणमेव भगवद्ज्ञानं, भगवत्साक्षात्कारः भविष्यति इति। एवञ्च अस्य श्लोकस्य अर्थः कः इदानीम्? ये अयम् अन्वयः कथं भवति? अन्वयः एवं वर्तते। कथम् अन्वयः वर्तते? महामुनिकृते श्रीमद्भागवते निर्मत्सराणां सतां परमः कैतवः प्रोज्झितकैतवः धर्मः अत्र वर्तते। धर्मः अत्र प्रतिपाद्यः वर्तते। अनन्तरं पुनः तापत्रयोन्मूलनं शिवदं वस्तु अत्र वेद्यं वास्तवम् इति द्वितीयं वाक्यम्। अनन्तरं प्रयोजनं किम् इति उच्यते? शुश्रूषुभिः कृतिभिः शुश्रूषुभिः ईश्वरः सद्यः हृदि अत्र अवरुध्यते, तत्क्षणात्
हृदि अवरुध्यते इति अत्र अन्वयः सम्पन्नः एवञ्च अधिकारी विषय प्रयोजन सम्बन्धानां निरूपणम् अस्मिन् ग्रन्थे कृतः अतः श्रीमद्भागवतम् अस्माभिः अध्येयं भवति इति उच्यते अधिकारं फलं चैव प्रतिपाद्यं च वस्तु यत् स्मृत्वा प्रारभतो ग्रन्थं करोतीशो महत्फलम् इति वामनपुराणे उक्तम् वामनपुराणे किम् उक्तम् ग्रन्थस्य अधिकारी कः विषयः कः किं फलं वर्तते एतत् सर्वं ज्ञात्वा अनन्तरं यदि भागवताध्ययनं क्रियते तर्हि महत्पुण्यम् अस्माकम् उपलभ्यते इति वामनपुराणे उक्तम् अतः ग्रन्थस्य आरम्भे अधिकारिविषयप्रयोजनसम्बन्धानां निरूपणं क्रियते तद् ज्ञातव्यं च इति अत्र उक्तं वर्तते अतः सुरेशाचार्यः वदति किं वदति पद्मावती हरये नमः इति वदति श्रीकृष्णार्पणमस्तु धर्मप्रोचितकैतवोत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं भवत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैः ईश्वरः सद्यो हृदि अवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिः तत्क्षणात् इदानीं सर्वैः वक्तं श्लोकः हा शीघ्रम् एकवारं वदतु त्रिविक्रमः धर्माप्रोचितकैतवोत्र परमा निर्मत्सराणं सतम् वेद्यं वास्तवमत्र वस्तु शिवदं तपत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परेश्वरः सद्यो हृद्यवरुध्यते प्रकृतिभिः शुश्रूषुभिस्तत्क्षणात् धर्मः प्रोचित कैतवोत्र परमो निर्मत्सराणां सतं वेद्यं वास्तवमत्र वस्तु शिवदं तपत्रयोन्मूलनम् श्रीमान् भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते प्रकृतिभिः शुश्रूषुभिस्तत्क्षणात् स्वामिनः धर्म प्रोजित कैतवोत्र परमो निर्मत्सराणं सतं वेद्यं वास्तवमत्र वस्तु शिवदं तपोत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परेश्वरः सद्य हृद्यवरुध्यते प्रकृतिभिः शुश्रूषुभिस्तत्क्षणात् रात्रौ किं करणीयम् इदानीं रात्रौ यदा निद्रा आगच्छति तत्पूर्वं धर्मप्रोद्यतकैतवोत्र परमो अत्र शब्दानाम् अर्थः कः अन्वयः कथम् अत्र कः विषयः अधिकारी कः प्रयोजनं किं कथं निरूपितम् इति मनसि एव आलोचना करणीया कथं वा तेन अस्माकं दृढं संस्कारः समुत्पद्यते हरये नमः श्रीकृष्णार्पणमस्तु надо объяснять, вы вроде все рассказали там, или все понятно, да? Ну, все равно как-то обрывочно я местами проваливалась, может быть. Как-то нужно, да? Про Шанти было бы интересно вот это, потому что он Шанти объяснял, и вот эту разницу между, вот эту какую-то коллизию в отношениях Арджуны и этого, как Калави, вот там я вообще не понял, а там что-то похоже очень важное, интересное. Да, все понятно. Ну, то есть, он начал вопрос с того, что нужно ли, мы задаем вопрос, стоит ли изучать Шримад-Бхагаватам. Как понять, вначале об этом пишут. А где пишут? В Анубанда Чатуштхе пишут. Из Анубанда Чатуштхе мы можем понять, стоит нам изучать Шримад-Бхагаватам или нет. Он привел пример, если в начале книги пишется о том, что книга о Брахмане, а в конце книги говорится о том, что там
учат пищу готовить, то непонятно, что там за предмет и так далее. Поэтому говорится Анубандха Чатуштая. Анубандха Чатуштая – это, соответственно, Вишая, Грантасе Самбанда, Адхикари и Прайоджана, или Пхалам, плод. То есть тема, человек способен ее изучить, плод и, соответственно, Самбанда, то есть каким образом книга связана с этим. Он приводил пример. Если в книге заявляется о том, что будут говорить о брахмане, а в конце концов будут рассказывать о том, как пищу готовить, то сложно очень определить самбанду того, как эта книга или тема связана с книгой. Вот. А тут пратипадака бхава. Пратипадия – это то, что представляется в книге, а пратипадака, соответственно, то, что представляет или сама книга. Самбанда, она описывает это. То есть, каким образом предмет описывается в книге. Вот. Ну и дальше он стал говорить, что есть две темы у Шримад-Бхагаватам. Одна тема – это дарма, поэтому начинается со слова дарма, проджита кайта вутра. И причем не просто дарма, а высшая дарма. Высшая дарма – это дарма без ожидания плодов. Адхикари – это человек, который желает мокши. Фалам или прайоджана – это мокша. И, соответственно, самбанда, ну вот книга описывает Кришну или Бхагавана, и это… Это тема, и книга Шримад-Бхагаватам ее описывает, и поэтому ее стоит изучать. Да, он дальше объяснил, что такое парамадарма или тема Шримад-Бхагаватам. Это фалакама нарахитага, когда человек свободен от желания плодов. И это значит, он дальше начал говорить об адхикари. Кто такой адхикари? Адхикари – это тот, кто понимает, что действует Господь, а я подчиняюсь Ему и действую под Его руководством или по Его воле. Это настоящий адхикари, человек, способный понять эту книгу. И после этого он привел стих из третьей песни Титикшива Каруника, «Семь качеств адхикари». Ну и все понятно, он давал определение каждого, что такое терпение, что такое милость, что такое сухридах. Это человек, который любовь испытывает, не ненависть кому-то. Джата шатрава, тот, кто не воспринимает никого как своим врагом. Вот. И когда он стал объяснять шанта, качество шантага, он стал говорить, что шанта, человек может стать шантой, умиротворенным, только если он понимает, что все совершается по воле Господа. Что будет, то и будет. То есть, если у человека есть это понимание, что Господь за всем стоит, он становится шантой. И поэтому он сказал, что в Индии, когда человеку исполняется 60 лет и потом 80 лет проводят шашти шанти. То есть умиротворение, в 60 лет человек должен обрести умиротворение. Это реально означает, этот обряд означает, что человек напоминает, что пришло время отрешаться от бурной материальной деятельности и понимать, что все происходит по воле Господа. Вот. И дальше он говорит «Мацари рахитага», «Адхикари». Все эти качества означают, что человек саду. Саду значит мацари рахитага, у него нет зависти. Но что это значит? Был ли Арджуна свободен от зависти? Он говорит, был. Кришна об этом говорит в 9 главе, что ты анасуеве. Я тебе независливому говорю. И анасуе и нирмацаранам – это одно и то же. Но, тем не менее, иногда Арджуна испытывал уколы зависти, как в случае с Акалавьей. То есть отсутствие зависти не означает полное отсутствие зависти. Иногда при каких-то обстоятельствах зависть может прийти в сердце человека, но
он должен ее отбросить. То есть независтливый человек – это не тот, который уколов зависти полностью не испытывает, а тот человек, который, как только эти уколы пришли, он не поддается им и отбрасывает их. Вот. Ну, и дальше, соответственно, он объяснял, что такое вастовым. Вастовым это, или васту, это нитья, не раста дошам, предмет, который всегда свободен от каких-то изъянов, и, соответственно, пурна садгуна, садгуном, тот, кто обладает всеми, полностью всеми шестью качествами. В этом смысл вастовым. Васту – это вечный предмет, то есть, иначе говоря, второй предмет, помимо дармы, это сам Кришна. Вторая тема Шримад-Бхагаватам – это Кришна, Брахман или Бхагаван. Это одно и то же синонимы в данном случае. Вот, таким образом, есть эти две темы – парамадарма и то, что нужно постичь ведьевам васту. Ведьям васту. Постижимо через эту книгу васту, то есть нечто существующее. А пратихатам, что значит нитьям вечной. Кришна является апратихатам, он никогда не исчезает, никогда не уничтожается. Дальше он дал определение Сканды Пураны, что такое васту. Васту – это то, что существует везде, нечто всепроникающее. Васанат васту, сарвешу дахишу васати, тот, кто дахешу, тот, кто пребывает во всех телах, тот есть васту. Это определение из Сканда Пураны, то есть васту – это Кришна. Таким образом, вторая тема, помимо дармы этой книги, это сам Кришна. Вот. И он дальше говорил про то, что есть два значения слова васту – аваява артха и рудии артха. Вот. Ирудия арта в данном случае – это тот, кто, пребывая в сердце каждого живого существа, также награждает каждое живое существо страданиями – самсара, дукам, дадати. Уж это я не знаю, как точно объяснить. Вот. Но, по крайней мере, он говорил, что есть аваева артха, слово васту, ирудия артха, и упомянул об этом. И дальше он стал говорить «ким ва парая». Зачем? Ничего другого в этом нет. Артхи нет, камы нет. А почему? Потому что есть дарма, и дарма – это то, что дает мокшу. Плод этой книги про йоджана мокша, соответственно, есть парамадарма. Вот. И все. Все остальное понятно. Тапотрайон муланам. Понятно, Бхагаван есть ведьям, Шримад Бхагаватам Махамуни Крите Ведавьяс написал его. И дальше он говорит, какой плод, каким образом, где тут плод или прайоджана этой книги описано. Садья Хридья Варудиты Тракритибиш. Это значит, что Сакшат Ишварасья Парокша Гьянам. Человек сразу же получает непосредственное знание о Боге, прямое, непосредственное, экспериментальное знание о Парокша Гьяну, получает его незамедлительно. Кто получает? Тот, кто шушрушу, то есть тот, кто подчиняется своему гуру. Можно прочитать Бхагаватам, но при этом полностью мы не поймем. Что-то мы поймем, но по-настоящему понять или получить опыт присутствия Бога в сердце можно только, если человек шушрушу, то есть слушается своего духовного учителя. Вот. Как Махараджа Парикшит, который сразу же получил освобождение. Ну и, соответственно, дальше он говорил, почему два раза садья и такшана. Потому что садья может быть сейчас, сейчас понятие растяжимое, а таткшанат значит незамедлительно человек этого парокша гьяну получает или незамедлительно человек освобождается от материи, если он всем этим правилам
соответствует. Ну и поэтому, соответственно, вот есть это Анубанда Четуштая. Ну и дальше он сделал. Дальше он сделал Ланвы. Все понятно, да? Спасибо большое. Спасибо. Спасибо. Я не знаю, нужно было, не нужно, но в любом случае. Спасибо. Спасибо.